ओम श्री परमात्मने नमः। अथ नवमोऽध्याय। श्रीसुवाच ते अन्योन्यतोऽसुरापात्रं हरन्त्यस्त्यक्तसौहृदाः क्षिपन्तो दस्युधर्माण आयान्तीं ददृशो स्त्रियम् अहो रूपम् अहो धाम अहो वस्यान्वया इति ते तामभिद्रुत्य पप्रच्छुर्जातरक्षया का त्वां गञ्जफलासाक्षी कुतो वा किं चिकीर्षसि कस्यासि वधूवामोरुमन्थन्तीव मनांसिना न वयं त्वमहरैर्दैत्यै सिद्धगन्धर्वचारिणैः नास्पृष्टपूर्वां जानीमो लोके सैष कुतो नृभि नूनं त्वं विधिना शुभ्रो प्रेषितासि शरीरिणां सर्वेन्द्रियमनाप्रीतिं विधातुं सङ्गृह्णे निखिं सा त्वं नास्पर्धमानानामेकं वस्तुनि मानिनी ज्ञातीनां बद्धवैराणां संविदत्सु सुमध्यमे वयं कस्य पदायादा भ्रातरं कृतपौरुषाः विभज्यस्व यथा न्यायं नैवं भेदो यथा भवेत् इत्युपामन्त्रितो दैत्यर्मायायो सिद्धुपरहरि रहस्यरुचिरापाङ्गे निरीक्षन्निदमिदम् अब्रवीत्। श्रीभगवानुवाच कथं कस्य पदायादा पुंसल्यां मयि सङ्गताः विश्वासं पण्डितो जातु कामिनीषु न याति शालावृकाणां स्त्रीणां च स्वैरिणीनां सुरद्विषा सङ्ख्यानाहुर्नित्यानि नूत्नं विचिन्वताम्। श्रीशुकुवाच यदि ते क्षैलितैस्तस्या आश्वस्तमनसोऽसुरा जहासुरभावगम्भीरं ददुश्चामृतभाजनं ततो गृहीत्वामृतभाजनं हरिर्विभास ईशत्स्मितशोभया गिरा यद्युप्युपेतं क्वच साधु वा कृतं मया वो विभजेषु धामिमाम् इति अविवारतं तस्या आकर्ण्यासुरपुङ्गवाः अप्रमाणविदस्तस्यास्ततत्यन्यमंसत अथोपोष्ये कृतस्नाना हुत्वा सा हविषानलं दत्त्वा गोवी प्रभूतेभ्यः कृतस्वस्तनया द्विजैः यथोपजोषं वासांसि परिधाया तानि ते कुशेषु प्राविशन् सर्वे प्राग्रसेषु विभूषिताः प्रामुखेषु उपविष्टेषु सुरेषु दितिजेषु च धूपामोदितशालायां जुष्टायां माल्यदीपकैः तस्यां नरेन्द्रकरभूरुसदुत्कुलश्रोणीतटालसगतिर्मद्विह्वलाक्षी सा कूजति कनकनूपुरसिञ्जितेन कुम्भस्तनी कलशपातिरथाविशेष तां श्रीसखीं कनककुण्डलचारुकर्णनासा कपोलवदनां परदेवताख्यां संवीक्ष्य सम्मुहुरस्मितवीक्षणेन देवासुराविगलितस्तनपट्टिकान्ताम् असुराणां सुधादानं सर्पाणामिव दुर्नयं मत्वा जातिर्निशंसानां न तां व्यभजत्यच्युतः कल्पयित्वा पृथक् पङ्क्तिरुभयेषां जगत्पतिः तांसोपवेशयामास स्वेषु शेषु च पङ्क्तिषु दैत्यान् गृहीतकलशो वञ्चयन् उपसञ्चरैः दूरस्थान् पाययामास जरामृत्युहरां सुधाम् ते पालयन्तः समयं सुराः सुकृतिं नृप तूष्णीमासन् कृतस्नेहा
स्त्रीविवादजुगुप्सया तस्यां कृतातिप्रणयापायकातराः बहुमानेन चाबद्धा नोचु किञ्चन विप्रियं देवलिङ्गप्रतिच्छन्नं स्वर्भानुर्देव संसदि प्रविष्टा सोमं पिबच्चन्द्रार्काभ्यां च सूचिता चक्रेण क्षुरधारेण जहार पिबता शिरा हरिस्तस्य कबन्धस्तु सुधया प्लावितोऽपतत् शिरस्त्वामरतानीतमजो ग्रहमचीक्लृप्त यस्तु परमणि चन्द्रार्का अभिधावति वैरिः पीतप्रायमृते दैविर्भगवान् लोकभावना पश्यताम सुरेन्द्राणां स्वं रूपं जगृहे हरिः एवं सुरासुरगणा समदेशकालहेत्वर्तकर्म मतयोऽपि फले विकल्पा तत्रामृतं सुरगणा फलमञ्जसापो यत्पादपङ्कजरजः शृणयान दैत्याः यद्युज्यते यसुव सुकर्मणो वचोभिर्देहात्मजादिसुरभिस्तत्सत्पृथक्त्वात् तैरेव सद्भवति यत्कृते अपृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने नवमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ दशमोऽध्यायः। श्री शुक उवाच इति दानवदैतेया नावीन्दन्नमृतं नृप युक्ता कर्मणि यदास्य वासुदेवपराङ्मुखा साधित्वामृतं राजन् पाययित्वा शोकान् सुरान् पश्यतां सर्वभूतानां व्ययौ गरुडवाहनः सपत्नानां परावृद्धि दृष्ट्वा ते दितिनन्दनाः अमृष्यमाणाम् उत्पेतुर्देवान् प्रत्युद्यतायुधा तथा सुरगणाः सर्वे सुदया पीतयैदिताः प्रतिसंयुयुधु शस्त्रनारायणपदाश्रयाः तत्र दैवासुरो नाम रणः परमः दारुणः रोदस्युदन्मतो राजंस्तमुलो रोमहर्षणा तत्रान्योन्यं सपत्नास्ते संरब्धमनसोरणे समासाद्या शिभिर्वाणनिजिर्विविधायुधैः सङ्ख्यतुर्यमृदङ्गानां भैरीडमॄणां महान् हस्तस्वरथपत्तीनां नदतां निःस्वनोऽभवत् रथिनो रथिभिस्तत्र पत्तिभिः सह पत्तयः हयाहयैरिभास्यैभैः समसञ्जन्त संयुगे उष्टैः केचिदिभैः केचित् परैर्युगधैः करैः केचिद् गौरमृगैर्दीप्यभिर्हरिभिर्भटाः गृद्धैकङ्कैर्वगैरन्येसेन भासयस्तिमङ्गलैः सर्वैर्महिषैः खड्गैर्गोर्वशैर्गवयारुणैः शिवाविराकुभिः केचित् प्रकलाशैः सशरणैः वस्तैरेकैः कृष्णसारैर्हंसरण्यैः च शूकरैः अन्ये जलस्थलखगैः सत्परिविकृतिर्विग्रहैः सेनयोरुभयो राजन् पीशुस्ते अग्रतोऽग्रतः चित्रध्वजपटैः राजन् नादपत्रैः सितामलैः महाधनुर्वज्रदण्डैर्व्रजनैर्वारिचामरैः बातोद्धूतोत्तरोष्णिश्रैः शैलचिरभिर्वर्मभूषणैः स्फुरद्भिर्विशरदैः शस्त्रैः सुतरां सूर्यरश्मिभिः देवदानववीराणां ध्वजन्योपाणुनन्दनः रेजतुर्वीरमालाभिर्यादशामिव सागरौ वैरोचनो बलिसङ्ख्येशोऽसुराणां चमूपतिः यानं वैहायसं नाम कामगमयनिर्मितं
सर्वसाङ्ग्रामिकोपेतं सर्वाश्रयमयं प्रभो अप्रतकर्क्यमनिर्देशं दृश्यमानं वदर्शनम् आश्रितस्तद्विमानाग्रं सर्वानीकाधिपैर्वृतः वालव्यजनछत्राग्रैरेजे चन्द्रैवोदये तस्यासन्नु सर्वतो यानयूथानां पतयोऽसुरा नमुचि संवरो बाणो विप्रचित्तिरयो मुखा द्विमूर्धा कालनाभूवत् प्रहेतिर्हेतिर्विल्वलः शकुनिर्भूतसन्तापो वज्रदंष्टो विरोचनः हयग्रीवाशङ्कुशिरा कपिलो मेघदुन्दुभिः तारकश्चक्रधृकशम्भो निशम्भो शम्भोत्कला अरिष्टो वरिष्ठनेविश्च मयश्च त्रिपुराधिपः अन्ये पौलोमुतालेया निमात कवशादया लब्धभागा सोमस्य केवलं क्लेशभागिनः सर्वे ते रणमुखे बहुशो निर्जितामराः सिंहनादान् विमुच्यन्ता शङ्खादध्वुर्महारवान् दृष्ट्वा सपत्नानुत्सिक्तान् बलवितकुपितो वृषम् ऐरावतं धिक्करिणमारूढा सुशुभेश्वराट् यथास्त्रवक्प्रस्रवणमुदयाद्रिमहर्पति तस्यासन् सर्वतो देवा नानावाहध्वजायुधाः लोकपालाः सगणैर्वायव्य अग्निर्वरुणादया ते अन्योन्यम् अभिसंसृत्य क्षिपन्तो मर्मभिर्मिथः आह्वयन्तो विशन्तोऽग्रे युयुधुर्द्वन्द्वयोधिनः युयोधो बलिरिन्द्रेण तारकेण गोऽस्यत् वरुणो हेतिना युध्यन्मित्रो राजन् प्रहेतिना यमस्तु कालनाभेन विश्वकर्मा मयेन वै शम्भुरो युधे त्वष्ट्रा सवित्रा तु विरोचना अपराजितेन नमो शिरस्विनो वृषपर्वणा सूर्यो बलिसुतैर्देवो बाणज्येष्ठैः शतेन च राहुडा च तथा सोम तुलोम्ना युधे नीलः निशुम्भशुम्भयोर्देवी भद्रकाली तरस्विनी वृषाकपिस्तुजम्बेन महिषेण विभावसु इल्वला सावातापिर्ब्रह्मपुत्रैरिन्दम कामदेवेन दुर्मर्ष उत्कलो मातृवीशः बृहस्पतिशोषनसा नरकेण सनश्चरेय मरुतो निवातकवचै कालयैर्वशयोमरा विश्वे देवास्तु पौलोमयैः रुद्राः क्रोधवशैः सा ता एवामाजवसुरासुरेन्द्रा द्वन्द्वेन संहृतसयुध्यमाना अन्योन्यमासाद निजगुरोजसा जिगीषवस्तीक्षणसरासितोमरैः भुसुण्डभिश्चक्रगददृष्टिपट्टिशैः शक्त्युल्मखैः प्रासपरश्वधैरपि निःसृष्वल्लैः परिगैः समुद्गरैः सविन्दपालैश्च शिरांस चिक्षुदुः जग्गजांस्तुरङ्गाः सरथा पतातया सारोहवाहा विविधा विखण्डिताः निगृत्य बाहु रुशिरोदराङ्घ्रय छिन्नध्वे ध्वजे श्वासतनुत्रभूषणाः तेषां पदाघातरथाङ्गशोणिता दायोधनानुद्बलमुत्थितदा रेणुर्दिशङ्खं धुमणिं च साधयन् नैवर्तास्रगस्त्रुभिः परिप्लुतात् शिरोभिरुद्भूतकिरीटकुण्डलैः सन्नभ्यदृग्भिः परिदष्टच्छदैः महाभुजैः सावरणैः सहायुधैः सा प्राश्रिता भूकरवोर्विरिभवौ कमन्दाशस्त्रचोत्पेतु पते स्वशिरो अक्षिभिः
दोर्दण्डैराधावन्तो भटान् वृधे बलिर्महेन्द्रं दशभिस्त्रिभिरावतं शरैः चतुर्विंशतिरुवाहानेकेनारोहमार्चयत् शताना पतता शक्रस्तावद्भिः शीघ्रविक्रमः शिक्षेति निशितैर्वल्लैर्सम्प्राप्तान् सन्निव तस्य कर्मोत्तमं वीक्ष्य दुर्मसा शक्तिमाददे तां ज्वलन्तीं महोल्काभ्यां हस्तस्थामक्षिणद्धरी तथा शूलं तथा प्रासं ततस्तोऽमृतमृष्टयः यद्यक्षस्त्रं समादद्यात् सर्वं तदच्छिन्नद्विभुः ससर्जाथासुरीं मायामन्तर्धानगतोऽसुरः तथा प्रादुरोच्छैलं सुरानीकोपरि प्रभो ततो निपेतुस्तरवो दहिमानं दवाग्निना शिलासटङ्कशिखराश्चूर्णयन्तो दिशुदलं महोरगाः समुत्पेतुर्दन्दशूकाः सवृश्चिकाः सिंहव्याघ्रवराहाश्च मर्दयन्तो महागजान् यातु धान्यस्य शतसा शूलहस्ता विवाससः छिन्दिभिन्दिति वादिन्यस्तथा रक्षो गणा प्रभो ततो महागणो व्योम्नि गम्भीरपरुषस्वनः अङ्गारान् मुमुचुर्वातैराहतास्तन इत्नवः सृष्टो दैत्येन सुमहान् वह्नि श्वसनसारथि सांवर्तक इवात्युग्रो विबुध्य ध्वजनीमधाक तथा समुद्र उद्वेला सर्वथा प्रत्यदृश्यत प्रचण्डवातैरद्भुत तरङ्गावर्तभीषणः एवं दैत्यैर्महामायैर्लक्ष्यगतिभीषणैः सृज्यमानासु मायासु विदसेदुसुरसैनिकाः न तत्प्रतिविधं यत्र विदुरिन्द्रियादयो नृप ध्याता भ्रातुरभूत तत्र भगवान् विश्वभावना तथा सुपर्णान् सकृताङ्ग्रविग्रहपल्लवा विसङ्गवासा नवकञ्जलोचनः अदृश्यता अष्टायुधबाहुरुल्लस श्रीकौस्तुभानर्घ्यकिरीटकुण्डला तस्मिन् प्रविष्टे असुरकूटकर्मजा मायाविनेसुर्महिना महीयसा स्वप्नो यथा हि प्रतिबोध आगते हरिस्मृतिः सर्वविपद्विमोक्षणं दृष्ट्वा मृधे गरुडवाहमिव भारिवाह आविद्यशूलमहिनोदतकालनेमि तल्लीलया गरुडमूर्धिपदगृहीत्वा तेनाहन्नृपसवाहामरिं त्रयधीशा मालीसुमाल्यातिबलो युधिपेततुर्य चक्रेण कृतशिरसावथ माल्यमांस्तम् आहत्य तिग्मदयाहनदण्डजेद्रं तावक्षिरोक्षी नदरेन्नदतोऽर्णा अद्यः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे देवासुर संग्रामे 10वां अध्याय। बोलिए वृंदावन बिहारी लाल जी की जय। अथ एकादशो अध्याय। श्री शुक उवाच अथोऽसुरा प्रत्युपलब्ध चेतसा परस्य पुंसा परयानुकम्पया जङ्घुर्वशं शक्रसमीरणादय तांस्तान् शृणेयैरभिसंहिता पुरा वैरोचनाय सन्नब्धो भगवान् पाकशासना उदयच्छत यदा वज्रं प्रजाहाहेत चुक्रुषो वज्रपाणिस्तमाहेदं तिरस्कृत्य पुरस्थितं मनस्विनं सुसम्पन्नं विचरन्तं महाविदे नटमन्मूढमायाभिर्मायेशाननुजिगीषसि जित्वा बालान् निबन्धाक्षान् नटो भरति तद्धनम् आरुरुक्षन्ति मायाभिर्वृत्तिस्य प्रसन्ति ये दिवं तान् स्यून् विधुनोम्य
ज्ञानपूर्वस्य मास्य पदादधा सोऽहं दुर्मायिनस्ते अद्य वज्रेण शतपर्वणा शिरो हरिष्ये मन्दात्मन्घटस्व ज्ञातिभिः सह। बालिर्वाच संग्रामे वर्तमानानां कालशोधितकर्मणां कीर्तिर्जयोर्जयोर्मृत्यु सर्वेषां सर्वनुक्रमात् तदिदं कालरसनं जनाः पश्यन्ति सूरयः न हृष्यन्ति न शोचन्ति तत्र यूयं पंडिताः न वयं मन्यमानानाम् आत्मानं तत्र साधनं गिरो वा साधुशोच्यानां गृहीमो मर्मताडना। श्रीशुकुवाच इत्याक्षिप्य विभुं वीरुं नाराचैर्वीर्यमर्दनः आकर्ण्यपूर्णैरहन्दाक्षैराहतं पुनः एवं निराकृतो देवो वैरिणा तथ्यवादिना नामस्यत्तदिक्षेपं तोत्राहतैव दीपा प्राहरत्कुलिशं तस्मा अमोघं परमर्दनः शयानो नैपतद्धूमो छिन्नपक्षिवाचला सखायं पतितं दृष्ट्वा जम्बो बलिसखासुरत् अभयात् सवृदं सख्युरहतस्यापि समाचरन् ससिंहवासाद्य गदामुद्यम्य तन्हसा जत्रावताडयश्चक्रं गजं चासु महाबलः गदाप्रहारव्यथितो प्रसंविवलितो गजः जानुभ्यां धरणिं स्पृष्ट्वा कस्मलं परमं ययौ ततो रथो मातलिना हरभिर्दशशतैर्वृतः आनीतो दीपम् उत्सृज्य रथमारुरुहे विभो तस्य तत्पूजयन् कर्मं यन्तुर्दानवसत्तमः शूलेन ज्वलतां तं तु स्मयमानो आहन्वृधे सेहेरुजं सुदुर्मसां सत्त्वं आलम्ब्यमातली इन्द्रो जम्बस्य संक्रुद्धो वज्रेणापाहरच्चिरा जम्बं श्रुत्वा हतं तस्य ज्ञातयो नारदादृशे नमुश्चिष्य बलः पाकस्तत्रापेतुस्त्वरान्विताः वचोभिः परुषैरिन्द्रे मर्दयन्तोऽस्मि मर्मशो शरैर्वाकिरन्मेघाधाराभिरिव पर्वतं हरीन्द्रशस्तान्याजौ हरयस्वस्य बलः शरैः तावद्भिर्दयामासं युगपल्लगुहस्तवान् शताभ्यां मातलीपाको रथं सा अव्ययं पृथक् सकृत्सन्धानमोक्षेण तदद्भुतं भूद्रणे नमुचि पञ्चदशभिः स्वर्णपुङ्खैर्महेशुभिः आहृत्यवन दत्सङ्ख्ये स तोयैव तोयदा सर्वथा सरकूटेन शक्रं सरथ सारथिं छादयामा सुरसुरा प्राविटश्रुतं इवाम्बुदा अलक्ष्यन्तस्तमतीव विह्वला चुक्रुसुरदेव गणासहानुगाः अनायका शत्रुबलेन निर्जिता गणिपथा भिन्ननवो यथार्णवे ततस्तुरासा डिसुबद्धपञ्जरात् विनिर्गता सा स्वरथध्वजाग्रणी बभौ दिशः खं पृथिवी चरोचयन् स्वतेजसः सूर्यैव क्षपाध्यये निरीक्ष्य पृतनां देवाः परैरभ्यर्दितां रणे उदयक्षद रिपुं हन्तुं वज्रं वज्रधरोरुषा स तेनैवाष्टधारेण शिरसि बलपाकयोः ज्ञातीनां पश्यतां राजन् अञ्जहार जनयन् भयं नमुचिस्तद्वधं दृष्ट्वा शोकामरुसरुषान्वितः जिङ्घासुरीन्द्रं नृपते चकार परमोद्यमम्
अस्मसारमयं शूलं घण्टावत्तेमभूषणं प्रगृह्याभ्यद्रवत् क्रुद्धो हतोऽसीत् प्राहिणोदेवराजाय निनदन् मृगराडिव। तदा पतत् गगनतले महाजवं विचिक्ष्यते हरिऋषिसहस्रधा तमान् रप्यकुलसेन कन्दरे तुषान्वितस्त्रिदशपतिशिरोहरन् न तस्य हि त्वचमपि वज्रऊर्जितो बिभेदया सुरपतिनोजसेरिता तदद्भुतं परम् अतिवीर्यभिवृत्तवित्तिरस्कृतो नमुचितशिरोधरत्वचा तस्मान् इन्द्रो अविवेकशत्रोर्व्रजः प्रतिहतो यथा किमिदं दैवयोगेन भूतं लोकविमोहनम् येन मे पूर्वमन्त्रीणां पक्षच्छेदः प्रजात्यै क्रतो निमिषितां भारैः पतत्रैः पततां भुवि तपासारमयं त्वाष्टं वृत्तो येन विपाटिता अन्ये चापि बलोपेता सर्वाश्रैरचतत्वचः सोऽयं प्रतिहतो वज्रो मया मुक्तो वसुरे अल्पके नाहं तदा दधे दण्डं ब्रह्मतेजोऽप्यकारणम् इति शक्रं विसीदन्तं माहवागशरीरिणी नायं शुष्कैरथो नार्दैर्वधमर्हति दानवः मस्यास्मै यद्वरो दत्तो मृत्युर्नैर्वार्धशुष्कयोः अन्तो अन्यश्चिन्तनीयस्ते उपायो मघवन्रिपो तां दैवीं गिरमाकर्ण्य मघवान् सुसमाहिता ध्यायान् फेनमथा पश्यद् उपायं उभयात्मकं न शुष्केण न चार्येण जहार न मुचे शिरः न तुष्टुर्मुनिगणा माल्यैश्चावाकिरन् विभुं गन्धर्वमुख्यो जगतुर्विश्वाव सुपरावसु देवदुन्दुभयो नेदुर्नर्तक्यो न नृतुर्मुदा अन्ये वेयं प्रतिद्वन्द्वान् वायव्यग्निवरुणादयः सूदयामासुरस्त्रौघैर्मृगान् केसरिणो यथा ब्रह्मणा प्रेषितो देवान् देवर्षि नारदो नृप वारयामास विबुधान् दृष्ट्वा दानव संशयं नारदुवाच भवद्भिरमृतं प्राप्तं नारायणभुजाश्रयै श्रिया समेधिता सर्व उपारमत विग्रहात् श्रीशुकुवाच संयम्यमनुसंरभ्य मानयन्तो मुनिर्वचा उपगीयमानानुचरयुत सर्वे त्रिविष्टपं ये अवशिष्टारणे तस्मिन् नारदानुमतेन ते बलिं विपन्नमादाय अस्तं गिरिम् उपागमन् तत्राविनिष्टा वयवान् विद्यमान शिरोधरान् उष्णाजीवयामास सञ्जीवन्यासविद्यया बलिशोषणसा स्पृष्टा प्रत्यापन्नेन्द्रियस्मृति पराजितोऽपि नाखिद्यलोकतत्त्वविचक्षणः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे देवासुरसंग्रामे एकादशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ द्वादशोऽध्यायः। श्रीबादरायणिरुवाच वृषध्वजो निसंवेदं योषिदुप्रेण दानवान् मोहयित्वा सुरगणान् हरिसोमं पायत वृषमारुह्य गिरिशा सर्वभूतगणैर्वृता सह देव्या ययौ दृष्टं यस्त्रास्ते मधुसूदना सभाजितो भगवता सादरं सोमया भवः सुपविष्ट उवाचेदं प्रतिपूज्यं स्मयन् हरिं। श्रीमहादेव उवाच देवदेव जगद्व्यापी जगदीश जगन्मय सर्वेषामपि भावानां त्वमात्मा वेतुरीश्वरा आद्यन्तावस्य यन्मध्यममिदन्यमन्यदहं बहिः यतो अव्ययस्य नैतानि तत्सत्यं बृहचित् भवान् तवैव चरणाम्भोजं श्रेयस्कामा निराशिषा विसृज्यो व्यथा सङ्गं मुनया समुपासते
तं ब्रह्म पूर्णमृतं विगुणं विशोकम् आनन्दमात्रं विकारमुन्ददन्यत् विश्वस्य हेतुरुदयस्थिति संयमानामात्मेश्वरस्य तदपेक्षितनयान्वेक्षा एकस्त्वमेव सदसत्त्वमद्वयं च स्वर्णं कृताकृतविमेव न वस्तुभेदा अज्ञानतस्त्वं जनर्विरतो विकल्पो यस्माद् गुणैर्व्यतिकरो निरुपाधिकस्य त्वां ब्रह्म केचिद्वयन्युत्युतधर्ममेके एके परं सदसतो पुरुषं परेशम् अन्ये अवयन्ति नवशक्तियुतं परं त्वां केचिन्महापुरुषमव्ययम् आत्मतन्त्रम् नाहं परारुषियो न च मरीचमुख्या जानन्ति यद्विरचितं खलु सत्त्वशर्गाः यन्मायामुचितसे चेतसि दैत्य मर्तादयः किमिति शश्वतभद्रवृत्ता सतं समीहितमदा स्थितिजन्मना सम्भूते हितं च जगतो भवबन्धमोक्षौ वायुर्यथा विशतिखं च चराख्यं सर्वं तदात्मकत् यावगमोऽवनृंसे अवतारा मया दृष्ट्वा रममाणस्य ते गुणैः सोऽहं तद् द्रष्टुमिच्छामि यदि ते योषि द्वपुर्धृतं येन सम्मोहिता दैत्या पायिताश्चामृतं सुराः तद्दृक्ष्वायाता परं कौतूहलं हिनः श्रीशुकुवाच एवम् अभ्यर्थितो विष्णुर्भगवान् शूलपाणिना प्रहस्य भावगम्भीरं गिरिशं प्रत्यभाषत श्रीभगवानुवाच कौतूहलाय दैत्यानां योषिदेशो मया कृता पश्यतासुरकार्याणि गते पीयूषभाजने तत्तेऽहं दर्शयिष्यामि दिदृक्षोऽसुरसत्तमा कामिना बहुमन्तव्यं सङ्कल्पो प्रबोधयं श्रीशुकुवाच इति ब्रुवाणो भगवांस्तत्रैवान्तर्धीयत सर्वतस्तश्चारयश्चक्षुर्भव आस्ते सहो मया ततो ददर्शोपवने वरस्त्रियं विचित्रपुष्पारुणपल्लवद्रुमे विक्रीडतीं कन्दुकलीलया लसद्दुकूलपर्यस्तनितमं मेखलाम् आवर्तनोद्वर्तनकम्पितस्तन् प्रकष्टहारो गुरै पदे पदे प्रपज्यमानामिव मदस्तश्चलत् पदप्रवालं नैतिं ततस्तथा दिक्षुम्भ्रमत कन्दुकशापलैर्वृशम् उद्विग्नतारायतलोललोचनां स्वकर्णविभ्राजितकुण्डलोलसत्कपोलनीला कपोलनीलालकं मण्डिताननां स्लतं दुकूलं कबरीं च विच्युतां सन्निहतं वामकरेण वल्गुना विनिघ्नतिमन्यकरेण कन्दुकं विमोहयन्तीं जगदात्ममायया तां वीक्ष्य देव इति कन्दुकलीलये सद्व्रीडा स्फुटितस्मृतिविशिष्टकटाक्षमुष्टा स्त्रीपेक्षणप्रतिसमीक्षणविवलात्मा तान्मातमन्दिकम् उमां स्वगणास्य वेद तस्यां कराग्रात् सतुकन्दुको यदा गतो विदूरं तनुवृच्य स्त्रिया वासा ससूत्रं लघुमारतो वरद्भवस्य देवस्य किलानुपश्यता एवं तां रुचिरापाङ्गी दर्शनीयां मनोरमां दृष्ट्वा तस्यां मनश्चक्रे विसर्जन्यतयां भवा किल तया बृहद्विज्ञानस्तत्कृतस्मरविह्वला भवान्या अपि पश्यन्त्या गतहीयस्तत्पदं ययौ सा तमायान्तमालोक्य विवस्रा व्रीडिता वृषं निलीयमाना वृक्षेषु हसन्ती नान्वतिष्ठत तामन्नवगच्छद् भगवान् भवा प्रमुषितेन्द्रिया कामस्य चावसंनीतं करेणुमिव यूथपा सोऽनुव्रज्यातिवेगेन गृहीत्वा निक्षिति स्त्रियं केशबन्ध उपानीय बाहुभ्यां परिस्वसजे सोऽभुगूढा भगवता करिणी यथा यतिस्तथा प्रसर्पन्ति विप्रकीर्णशिरोरुहा आत्मानं मोचयित्वाङ्गं सुजान्तरात् प्रार्धवत्सा प्रतुश्रोणी मायादेव विनिर्मिता तस्यासौ पदवी रुद्रो वीरो विष्णोरद्भुतकर्मणा
प्रत्यपद्यत कामेन वैरेणेव विनिर्जिता तस्यानुधावतो रे तस्य स्कन्दा मोघरेत सा सुस्मिनो यूथपस्येव वासितामनुधावतः यत्र यत्रापतन्महिमां रेतस्तस्य महात्मना तानि रूपस्य हेम्नस्य क्षेत्राणि या सन्महीपते सरितस्रसु शैलेषु वनेषु पवनेषु च यत्र काचा संरसयस्तत्र सन्निहितो वरा स्कन्ने रेतसिसोऽपश्यदात्मानं देवमायया जडीकृतं प्रशिष्टं सन्निवर्तत कस्मलात् अथावगतमाहात्म्यम् आत्मनो जगदात्मना अपरिज्ञेयवीर्यस्य नामेने तद्विहाद्भुतं तं विक्लवं व्रीडमालक्ष्य मधुसूदन उवाच परं प्रीतो बिभ्रस्त्वां पौरुषीं तनुं श्रीभगवानुवाच दृष्ट्वां तं विबुधश्रेष्ठं स्वां निष्ठामात्मना स्थिता जन्मे स्त्रीरूपया स्वैरं मोहितोऽप्यङ्गमायया को नु मे अतीतरेन्मायां विसक्तस्वधृते पुमान् तान् विसृजतीं भावान् दुस्तररामकृतात्मभिः श्रेयां गुणमयी माया न त्वामविभविष्यति मया समेता कालेन कालरूपेण भागसा श्रीशुकुवाच एवं भगवता राजन् श्रीवत्साङ्केन सत्कृतः आमन्त्रितं परिक्रम्य सगणा स्वालयं ययौ आत्मा सम्भूतां तां मायां भवानीं भगवान् भवा संसतां ऋषिमुख्यानां प्रीत्या अचष्टात् भारत अपि व्ययपस्यस्त्वमजस्य मायां परस्य पुंसा परदेवतायाः अहं कलानां ऋषभो विमुह्ये यया वसो वन्ये किमुता स्वतन्त्राः यः मां प्रक्षस्त्वमुपेत्य योगात् समासहस्रान्तयुपारत वै स एष साक्षात् पुरुषः पुराणो न यत्र कालो विशते न वेदः श्रीशुकुवाच इति ते अभितस्तात् विक्रमसाङ्ग्रधन्वना सिधो निर्मथनेन धृता पृष्ठे महाचला एतन्मुहुः कीर्त्यतो अनुशृण्वतो नरिष्यते जातु समुद्यमा क्वचित् यदुत्तमश्लोकगुणानुवर्णनं समस्तसंसारपरिश्रमापहम् असद्विषयमग्रिभावगम्यं प्रपन्नानमृतम् अमरवर्यानाशयत् सिन्धुमध्यं कपटयुवतिवेशो मोहयन् यः सुरारिं तमहम् उपसृतानां कामपूरं नतोऽस्मि। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कंदे शंकरमोहनम नाम 12वाध्याय। बोले वृंदावन बिहारी लाल जी की जय। अथ त्रयोदशोऽध्याय। श्रीशुकुवाच मनुर्विवशता पुत्र सार्धदेव इति श्रुता सप्तमो वर्तमानो तदत्पत्यानि मे शृणु इक्ष्वाकुर्नभगस्यैव दृष्ट्वा शरयातिरेव च नरिष्यन्यथो नाभागा सप्तमोदिष्ट उच्यते करुषस्य प्रसृतस्य दशमो वसुमान् स्मृतः मनोर्वैवस्वतस्यैते दशपुत्राः परन्तप आदित्या वसवो रुद्रा विश्वदेवो मरुद्गणा अश्विना विभ्रभो राजन्निन्द्रस्तेषां पुरन्दरा कश्यपोऽतिर्वसिष्ठस्य विश्वामित्रोऽथ गौतमः जमदग्निर्भरद्वाज इति सप्तर्षयः स्मृता अत्रापि भगवज्जन्म कश्यपादितेरभूत् आदित्यानां वर्जो विष्णुर्वामनरूपधृत् संक्षेपतो मयोक्तानि सप्तमन्वन्तराणि ते भविष्याणा यथ वक्ष्यामि विष्णोशक्त्यान्वितानि च विवस्वतस्य द्वे जाये विश्वकर्मसुते उभे संगे छाया च राजेन्द्र ये प्रागविते तव
तृतीयां वाढवामेके तासां संज्ञा सुताश्रया यमो यमी श्राद्धदेवस्यायास सुतां शृणु सावर्णिस्तपति कन्या भार्या संवरणस्य या सनस्य तृतीयो अभूदस्विनो बडवात्मजौ अष्टमे अंतर आयाते सावर्णिर्भविता मनु निर्मोक विरजस्काद्या सावर्णितनया नृप तत्र देवासु तपसो विरजा अमृतप्रभा तेषां विरोचन सुतो बलिन्द्रो भविष्यति दत्त्वेवां याचमानाय विष्णवे या पदत्रयम् रान्दमिन्द्रपदं वित्वा तथा सिद्धिं वाप्स्यति यो वसो भगवता बद्धा प्रीतेन सुतले पुनः निवेशितो वदिके स्वर्गादधुनास्ते स्वराडिव गालवो दीप्तिमान् रामो द्रोणपुत्राकृपस्तथा ऋष्यशृङ्ग्या पिता अस्माकं भगवान् बादरायणा इमे सप्तर्षयास्तत्र भविष्यन्ति स्वयोगता इदानीमासते राजन् स्वे स्वे आश्रममण्डले देवगुह्यात् सरस्वत्यां शौर्यभौम इति प्रभु स्थानं पुरन्दराद्भूत्या बले दास्यतीश्वरा नवमो दक्ष सावर्णिं मनुर्वरुणसम्भवा भूतकेतुरित्याद्यास्तत्सुता नृप पारामरीचिगर्भाद्या देवा इन्द्रोऽद्भुता स्मृता द्युतिमतप्रमुखास्तत्र भविष्यन्त्येष्यस्ततः आयुष्मतो अम्बुधारायां वृषभो भगवत्कला नवितायेन संराधां त्रिलोकीं भोक्ष्यतेऽद्भुता दशमो ब्रह्मसावर्णिरुपश्लोकसुतो महान् तत्सुता भूरिषेणाद्या हविष्मत्प्रमुखा द्विजा हविष्मान् सुकृती सत्यो जयो मूर्तिस्तदा द्विजा सुवासन्विरुद्धाद्या देवा शम्भुसुरेश्वरा विश्वक्सेनो विशुच्यां तु शम्भो सख्यं करिष्यति जाता स्वांसेन भगवान् गृहे विश्वसृजो विभुः मनुर्वै धर्मसावर्णिरेकादशमात्मवान् अनगतास्तत्सुतास्य सत्यधर्मादयो दश विहङ्गमा कामगमा निर्माणुचया सुरा इन्द्रस्य वैरित्य तेषां ऋषयश्चारुणादया आर्यकस्य सुतस्तस्त्र धर्मसेतुरिति स्मृता वैद्रितायां हरेरंस्त्रिलोकीं धारयिष्यति भविता रुद्रसावर्णी राजन् द्वादशमो मनु देववानुपदेवस्य देवसृष्टादयः सुता ऋतिधामा च तन्द्रे तत्रेन्द्रो देवास्य हरितादया ऋष्यस्य तपोर्मूर्तिस्तपस्व्याग्नाग्निग्रकादया स्वधामाख्यो हरेरंसा साधयिष्यति तन्मनु अन्तरं सत्यसहसा सुनृताया सुतो विभो मनुस्त्रयोदशो भाव्यो देवसावर्णिरात्मवान् चित्रसेन विचित्राद्या देवसावर्णिदेहजा देवासु कर्मसूत्रां संज्ञामिन्द्रो दिवस्पति निर्मोकतत्त्वदरसाद्या भविष्यन्यतृषयस्तदा देवहोत्रस्य तनय उपहर्ता दिवस्पते योगेश्वरा हरेरंसो वैङ्गतां सम्भविष्यति मनुर्वा इन्द्रसावर्णे चतुर्दशमये सति उर्गम्भीरबुद्ध्याद्या इन्द्रसावर्णिवीर्यजा पवित्राश्चाक्षुषा देवा शुचिरिन्द्रो भविष्यति अग्निर्बाहुर्शुचिशुद्धो मागधाद्यास्तपस्विना सत्रायणस्य तनयो बृहद्भानुस्तदा हरिवितानायां महाराज क्रियातन्तून्वितायिता राजंश्चतुर्दशैतानि त्रिकालानुगतानि ते प्रोक्तानि विर्मिता कल्पो युगसहस्रपरेयः इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तर अनुवर्णनम नाम त्रयोदशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ चतुर्दशोऽध्यायः। राजोवाच मन्वन्तरेषु भगवन् यथा मन्वादयस्ति मे यस्मिन् कर्मणि येन नियुक्तास्तद्वदस्य मे। ऋषिरुवाच मनो मनुपुत्रास्य मुनयस्य महीपते इन्द्रियासुरगणाश्चैव सर्वे पुरुषशासनाः यज्ञादयो या कथिता पौरुष्य तन्वो नृप मन्वादयो जगद्यात्रां नयन्ताभिः प्रचोदिताः चतुर्युगान्ते कालेन ग्रस्ताः श्रुतिगणान्यथा तापसा ऋषयो अपश्यन्तो धर्मः सनातनः ततो धर्मं चतुष्पादं मनोहरिणोदिता युक्ता सञ्चारयन्त्यद्याशेषे काले महीनृप पालयन्ति प्रजापालं यावदन्तं विभागसा यज्ञभागभुजो देवादि च तत्रान्विताश्च तैः इन्द्रो भगवता दत्तां त्रैलोक्यश्रियमूर्जितां भुञ्जानापाति लोकांस स्त्रीन् कामं लोके प्रवर्षति ज्ञानं चानुयुगं ब्रूते हरिसिद्धस्वरूपदृक् ऋषिरूपधरः कर्म योगं योगेशरूपदृक् सर्गं प्रजेशरूपेण दस्योन्हन्यात् स्वराङ् वपुः कालरूपेण सर्वेषां भावाय पृथग्गुणा स्तूयमानो जनैरेभिर्माया नाम रूपया विमोहितात्मभिर्नाना दशनैर्न दृश्यते। एतत् कल्पो विकल्पस्य प्रमाणं परिकीर्तितं यत्र मन्वन्तराण्याहुः चतुर्दश पुराविदा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे चतुर्दशोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ पंचदशोऽध्यायः। राजोवाच बले पदत्रयं भूमे कस्मादरिरायचत बले पदत्रयं भूमे कस्मादरिरयाचत भूतेश्वरा कृपणवल्लभार्थोऽपि वन्दतम् एतद्वेदुतमिच्छामि महत् कौतूहलं हि नः यज्ञेश्वरस्य पूर्णस्य बन्धनं चाप्यनागसा। श्रीशुकुवाच पराजितश्रीरसुभिश्च हापितो हीन्द्रेण राजन् मृगभिः सजीविति सर्वात्मना तान् भजत भृगून् बली शिष्यो महात्मार्थनिवेदनेन तं ब्राह्मणा भृगवा प्रीयमाणा अयाजयन्विश्वजितात् तृणाकं जिगीषमाणं विधिना विशिष्य महाभिषेकेण महानुभावा ततो रता काञ्चनपट्टनद्दोहयास हर्य स्वतुरङ्गवर्णा ध्वजस्य सिंहेन विराजमानो हुतासनादास हविर्भिरिष्टात् धनुष्य दिव्यं पुरुटोपनद्यं तूणावरिक्तो कवचं च दिव्यं पितामहस्तददौ च माला मम्लान् पुष्पां जलजं च शुक्रा एवं सविप्रार्जितयोधनार्थस्ततैकल्पितस्वस्तयोनथोऽथ विप्रान् प्रदक्षिणीकृत्य कृतप्रणामा प्रह्लादमामन्त्र नमस्कार अथारूह्यं रथं दिव्यं भृगो दत्तं महारथा शुश्रग्धरोऽथ सन्निह्य धन्वी खङ्गीधृते सुधे हेमाङ्गदलसद्बाहुः स्फुरन्मकरकुण्डलः राजरथमारूढो दिशणयथ यस्तैव हव्यभाट तुल्यैश्वरबलश्रीभिः स्वयूथैर्दैत्ययूथपैः इव खं दृग्भिर्दहद्भिर्परिधीनैव व्रतो विकर्षन्महीतिमासुरीं ध्वजनीं विभु ययाविन्द्रपुरीं सुरद्धां कम्पयन्निव रोदसी रम्याम् उपवनोन्नाद्यै श्रीमद्भिर्नन्दनादिभिः कूजद्विहङ्गमिथुनैर्गायन्मत्तं
मधुव्रतैः प्रवालफलपुष्पोरुभारशाखामरद्रुमैः हंससारसचक्राकार अण्डवकुलाकुलाः नलिन्यो यत्र क्रीडन्ति प्रमदासुरसेविताः आकाशगङ्गया देव्यावृतां परिखभूतया प्रकारेणाग्निवर्णेन साटालेनोन्नतेन चारुक्मपट्टपाटस्य द्वारैः स्फटिकगोपुरैः जुष्टां विभक्तप्रपथां विश्वकर्मविनिर्मितां सभाचत्वरथ्याढ्यां विमानैर्नैर्यद्बुधैर्युताम् शृङ्गाटकरमणिर्मयैर्वज्रविद्रुमवेदिभिः यत्र नित्यवयोरूपा श्यामा विरजभाषसा भ्राजन्ते रूपवन्नार्यो हर्षिभिरिव वह्नया सुरस्त्रीकेशबिभ्रष्टनवसौगन्धिकस्रजां यत्रामोदमुपादाय माङ्ग्रयावाति मारुतः हेमजालाक्षनिर्गच्छद्धूमेनागुरुगन्धिना पाण्डुरेण प्रतिच्छिन्नमार्गे यान्ति सुरप्रिया मुक्ता वितानैर्मणिर्हेम केतुभिर्नानापताकावलभिर्भिरावृतां शिखण्डिपारावतभृङ्गिनादितां वैमानिकस्त्रीकलगीतमङ्गलाम् मृदङ्गसङ्गानकन्दुदुभिस्वनैः सतालवीणामुरजश्रीवेणुभिर्नित्यैः सवाद्यैरुपदेवगीतकैर्मनोरमां स्वप्रभया चित्प्रभां यानं व्रजन्ति धर्मिष्ठा कलाभूतध्रुवसटा मानिना कामिनो लुब्धा ये विर्हीना व्रजन्ति यत् तां देवधानीं सावरूथिनी पतिर्भविर्समन्तादरुर्धे प्रतन्यया आचार्यदत्तं जलजं महास्वनं दद्मौ प्रयुज्यन् भयमिन्द्रयोषितां भगवांस्तमभिप्रेतबले परमोद्यमं सर्वदेवगणोपेतो गुरमेतदुवाचः भगवन् उद्यमो भूयान् बलेर्न पूर्वैरिणा अभिशयमिमं मन्ये केनासीत् तेजसोर्जिता नैनं कश्चित् कुतो वापि प्रतिव्योढुमधीश्वरा पिबन्निव मुखेनेदं लिहन्निव दिशो दश दहन्निव दिशो दृग्भिः संवरताग्निरिवोत्थिता ब्रूहि कारणमेतस्य दुर्दस्त्वमद्रिभोः ओजासहो बलं तेजो यत एतद् समुद्यमः गुरुरुवाच जानामि मघवच्छत्रोरुन्नतरेतरस्य कारणं शिष्यायुव्रतं तेजो भृगुभिर्ब्रह्मवादिभिः भवद्दितो भगवान् वापि वर्जयितेश्वरं हरिं नास्य शक्ता पुरस्थातुं कृतान्तस्य यथा जनाः तस्मान्निलयमुत्सृज्य यूयं सर्वे त्रिविष्टपं यातकालं प्रतीक्षन्तो यथा शत्रुर्विपर्यया एष विप्रबलोर्दर्गः सम्पृत्युर्जितविक्रमा तेषामेवापमानेन सानुबन्धो विनक्ष्यति एवं सुमन्त्रितार्थास्ते गुरुणार्थानुदर्शिना हित्वा त्रविष्टव्यं जग्मुगिर्वाणा कामरूपिणा देवेष्वसुनिलेनेषु बलिर्वैरोचना पुरीं ते वाधानीमधिष्ठाय वशं निन्ये जगत्त्रयं तं विश्वजैनं शिष्यं भृगवः शिष्यवत्सला सतेन हयमेधानाम् अनुव्रतं मया जयन् ततस्तदनुभावेन भुवनत्रयविश्रुतां कीर्तिं दिक्षु वितन्वान् सारेजूढराडिव बुभुजे चाश्रियं श्रद्धा द्विजदेवोपलम्बितां कृत्यमिमात्मानं मन्यमानो महामनाः
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे पञ्चदशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ षोडशोऽध्यायः। श्रीशुकुवाच एवं पुत्रेषु नष्टेषु देवमातादितिस्तथा ऋते त्रिविष्टपे पर्यतप्यदनाथवत् एकदा कश्यप तस्या आश्रमं भगवान् गात् निरुत्सवं निरानन्दं समाधेर्विलितशिरात् सा पत्नीं दीनवदनां कृतासनपरिग्रहा सभाजितो यथा न्यायं विदमाः कुरुद्वः अभ्यभद्रं न विप्राणां भद्रे लोके अधुना गतं न धर्मस्य न लोकस्य मृत्युच्छन्नानुवर्तिनः अपि वा कुशलं किंचित् गृहेषु गृहमेदिनी धर्मस्यार्थस्य कामस्य यत्र योगो ह्ययोगिनाम् अपि वातितयोऽभ्येत कुटुम्बासक्तया त्वया गृहात् पूजिता याता प्रत्युत्थानेन वा क्वचित् गृहेषु येषु तिथयो नर्चिता सलिलैरपि यदि निर्यान्ति ते नूनं फेरुराजगृहोपमा अप्यग्नयस्तु वेलायां न हुताः विशासति तयोग्निघ्नधिया भद्रे योषिते मयि कर्हिचित् यत् पूजया कामदुहान्याति लोकान् गृहान्विता ब्रह्मणो अग्निश्च वै विष्णो सर्वदेवात्मनो मुखम् अपि सर्वे कुशलिन्यस्तव पुत्रा मनीष्वनि लक्ष्ये अस्वस्थमात्मानं भवत्याः लक्षणैरहम् अदित्रुवाच भद्रं द्विजगवां ब्रह्मन्दधर्मस्यासजनस्य च त्रिवर्गस्य परं क्षेत्रं ग्राम्येदिङ्गृहाय मे अग्नयो अतितो वृत्वा वीक्षयो ये च लिप्सवः सर्वं भगवतो ब्रह्मन्ननुध्यानान् हरिष्यति को नु मे भगवन् कामो न सम्पद्येत मानसा यस्या भगवान् प्रजाध्यक्ष एवं प्रभासते तवैव मारीचे मनः शरीरजा प्रजा इमां सत्त्वरजस्तमोजुषा समो भवांस्तासुरादिषु प्रभो तथापि भक्तं भजते महेश्वरा तस्मादीश भजन्यां श्रेयश्चिन्तय सुव्रत यत्र श्रेयो रथस्थानास् सपत्नै पाहि न प्रभो परैर्विवासिता साहं मग्ना व्यसनसागरे ऐश्वर्यं शीर्यशास्थानं व्रतानि प्रबलैर्मम यथा तानि पुनः साधो प्रपद्येरन्ममात्मजा तथा विदेहि कल्याणं धिया कल्याणकृत्तमा श्रीशुकुवाच एवं व्यभ्यर्थितोऽदित्याकस्तामाः स्मयन्निव अहो महाबलं विष्णु स्नेहबद्धमिदं जगत् क्व देहो भवति कुन्नात्मा क्व चात्मा प्रकृते परा कस्य के पतिपुत्राद्या मोह एव हि कारणम् उपतिष्ठत पुरुषं भगवन्तं जनार्दनं सर्वभूतगुहावासं वासुदेवं जगद्गुरुं सा विधास्यति च कामन् हरिर्दीर्णानुकम्पनः अमोघा भगवद्भक्तिर्नेतरेतिर्मर्त्यम् अदितिरुवाच केनाहं विधिना ब्रह्मन् उपस्थ्यास्ये जगत्पतिं यथा मे सत्यसङ्कल्पो विदध्यात् स्वमनोरथम् आदिस्त्वं द्विजश्रेष्ठं विधि तदुपधावनम् आसुतुष्यति मे देव्या सीदन्त्या सा पुत्रकैकस्यपुवाच एतन्मे भगवान् पृष्टा प्रजा कामस्य पद्मजा यदा हते प्रवक्ष्यामि व्रतं केशवतोषणं फाल्गुनस्यामले पक्षे द्वादशाहं पयोवृता अर्चयेदरविन्दाक्षं भक्त्या परमयान्विता सिनीवाल्यां हृदा लिप्त्यं स्नायात् क्रोटिविदीर्णया यदि लभ्यते वै स्रोतस्येतं मन्त्रमुदीरयेत् तं देवादिदेवाराहेण रसाया स्थानमीक्षिता उद्धृतासु नमस्तुभ्यं पाप्मानं विप्रणाशय निर्वर्तितात्मनियमो देवम् अर्चेत समाहिता अर्चायां स्थण्डिले सूर्ये जले बहवो गुरावपि
नमस्तुभ्यं भगवते पुरुषाय महीयसे सर्वभूतनिवासाय वासुदेवाय साक्षिणे नमो व्यक्ताय सूक्ष्माय प्रधान पुरुषाय च चतुर्विशद्गुणाज्ञाय गुणसंख्यान हेतवे नमो द्विषीणे त्रिपदे चतुस्रंगाय तन्तवे सप्तहस्ताय यज्ञाय त्रयविद्यात्मने नमः नमः शिवाय रुद्राय नमः शक्तिधराय च सर्वविद्याधिपतये भूतानां पतये नमः नमो हिरण्यगर्भाय प्राणाय जगदात्मने योगेश्वर शरीराय नमस्ते योग हेतवे नमस्तादिदेवाय साक्षीभूताय ते नमः नारायणाय श्रसे नराय हरे नमः नमो मरगतश्याम वपुषे अधिगतस्त्रिये केशवाय नमस्तुभ्यं नमस्ते पीतवाससे त्वं सर्वरदा पुंसां वरेण्यवरदर्शव अतस्ते श्रेयसे धीरापादे रेणमुपासते अन्ववर्तन्तं देवां श्रीस्य तत्पादपद्मयोः स्पृहन्तं हि वामोदं भगवान् मे प्रसीदताम् एतैर्मन्त्रऋषिकेशं वावाहनं पुरस्कृतम् अर्चयेत् श्रद्धया युक्तापाद्योपस्पृशनादिभिः अर्चित्वा गन्धमाल्याद्यैः स्नपयेद्विभुं वस्त्रोपवीताभरणपाद्योपस्पर्शनस्तथा गन्धधूपादिभिश्चार्चेदं द्वादशाक्षरविद्यया ततं पयसि नैवेद्यं शाल्यन्नं विभवे सति ससर्पी सगुणं दत्त्वा जुहुयान्मूलविद्यया निवेदितं तद्भक्ताय तद्याद भुञ्जीत्वा स्वयं दत्त्वा आचमनमर्चित्वा ताम्बूलं च निवेदयेत् जपेदष्टोत्तरशतं स्तुतिं स्तुतिभिः प्रभुं कृत्वा प्रदक्षिणं भूमौ प्रणमेदं दण्डवन्मुदा कृत्वा शिरसि तक्षेषां देवम् उद्वासयेत् तथा द्वयवरान् भोजयेद् विप्रान् पायसेन यथोचितं भुञ्जीत तैरनुज्ञाता शेषां श्रेष्ठा सभाजितैः ब्रह्मचार्यथ तद्रात्रां स्वभूते प्रथमे यहनि स्नाता शुचिर्यथोक्तेन विधिना सुसमाहिता पैसा स्नापयित्वार्चेदयावदव्रतसमापनं पयोपक्षो व्रतमिदं चरेत् विष्णुर्वर्षिणा धृता पूर्वजुहुयादग्निं ब्राह्मणा सापि भोजयेत् एवं तो हरः कुर्वा द्वादशाहं पयोव्रता हरेराराधनं होमम् अर्हणं द्विजतर्पणं प्रतिपद्मिन्नमारभ्य यावन्शुल्कत्रयोदशि ब्रह्मचर्यमदस्वप्नं स्नानं त्रिश्रवणं चरेत् वज्रयेद् सदालापं भोगानुच्छावचांस्तथा अहिंसा सर्वभूतानां वासुदेव परायणा त्रयो दस्यामथो विष्णु सपनं पञ्चकैर्विभो कारयेच्छाष्टदृष्टेन विधना विधिको विधये पूजां च महतीं कुर्याद् वित्तसाठ्य विवर्जिता चरु निरूप्य पयसि विविष्टाय विष्णवे तेन पुरुषं यजेत सुसमाहिता नैवेदं चातिगुणवद दद्यात् पुरुषतुष्टिदम् आचार्यं ज्ञानसम्पन्नं वस्त्राभरणधेनुभिः तोषयेद्रित्विदश्चैव तद्विराराधनं हरे भोजयेत् तान् गुणवता सदन्नेन शुचिस्मृते अन्यांश ब्राह्मणासक्ता ये च तत्र समागता दक्षिणां गुरवे दद्यात्रिभ्यश्च यथार्हता अन्नादेनासुपाकांश्च प्रीणयेत् समुपागतान् भुक्तवत्सु च सर्वेषु दीनान्धकृपणेषु च विष्णोस्तत्प्रीणनं विद्वान् भुञ्जीति सह बन्धुभिः नृत्यावादित्रगीतैश्च स्तुतिभिः स्वस्तिवाचकैः
कारयेत् कथाभिश्च पूजां भगवतो अन्वहम् एतत् पयोव्रतं नाम पुरुषाराधनं परं पितामहेनावितं मया ते समुदाहृतं तं शानेन महाभागे सम्यक् चीर्णेन केशवम् आत्मना शुद्धभावेन नियतात्मा भजाम्यहम् अयं वै सर्वयज्ञाख्या सर्वव्रतमिति स्मृतं तपः सारमिदं भद्रे दानं शेश्वरतर्पणं तयैव नियमः साक्षात् एव चायमोत्तमः तपोदानं व्रतं यज्ञो येन तुष्यते यदोक्षजा तस्मादेव व्रतं भद्रे प्रयता श्रद्धया चर भगवान् परितुष्टस्ते वरानासु विधास्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अदितिर्पयोव्रत कथनं नाम षोडशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ सप्तदशोऽध्यायः। श्रीशुकुवाच इत्युक्ता सादती राजन् स्वभर्ता कश्यपेन वै अन्वतिष्ठत् व्रतमिदं द्वादशाहमतन्द्रिता चिन्तयत्येकया बुद्ध्या महापुरुषमीश्वरं प्रागेन्द्रियदुष्टा मनसा बुद्धिसारथि मनसेशाग्रया भुक्त्या भगवत्याखिलात्मनि वासुदेवे समाधाय चचारः पयोवृतं तस्याः प्रादुर्भूतान् भगवानादिपुरुषः पीतवासाश्चतुर्बाहुः शङ्खचक्रगदाधरा तं नेत्रगोचरं वीक्ष्य सहसोत्थाय सादरं ननाम भुविकायेन दण्डवत् प्रीतिविह्वला सोत्थाय बद्धाञ्जलिर्हृदिं स्थिता नोत्थे आनन्दजलाकुले क्षणा बभूव तूष्णीं पुलकाकुलाकृति तद्दर्शनात्युत्सवगात्रपेपथो प्रीत्यासनैर्गदगदया गिरा हरिं तुष्टावसादेव्यदिति कुरुद्वः उदीक्षति सा पिबतीव चक्षुषा रमापतिं यज्ञपतिं जगत्पतिम् अदितिर्वाच यज्ञेश यज्ञपुरुषास्युततीर्थपादस्तीर्थस्रवाश्रवणमङ्गलनामधेया मोदयाद्य समनः कृधीश भगवन्नसि दीननाथा विश्वास विश्वभवनस्थिसंयमाय स्वैरं गृहीत पुरशक्तिगुणाय भूम्ने स्वस्थाय संस्वद उपगृहीत पूर्णबोध व्यापादितात्मतमसे हरये नमस्ते आयु परं वपुरभीष्टमस्तुल्यलक्ष्मी द्रोहुरसा सकलयोगगुणा श्रीवर्गा ज्ञानञ्च केवलम् अनन्तभवन्ति तुष्टात्वत्तो नृणां किं सपत्न जयादिराशि। श्रीशुकुवाच अदित्वयं विस्तृतो राजन् भगवान् पुष्करे क्षणः क्षेत्रज्ञः सर्वभूतानामिति भोवाच भारत। श्रीभगवानुवाच देवमातर्भवत्या मे विज्ञातं चिरकाङ्क्षितं यत् सपत्नैर्हृतश्रीणां स्यावितानां स्वधामता तान् विनिर्जित्य समरे दुर्मदान् सुरर्षभान् प्रतिलब्धजयर्श्रीभिः पुत्रैरीक्षस्य उपासितुम् इन्द्रज्येष्ठैः स्वतनयैर्हृतानां युधि विद्वंसां स्त्रियो रुदन्तीरासाद्य द्रष्टुमिच्छस्ति दुःखिता आत्मजान् सुश्रमदान् त्वं प्रत्याहरते यशा श्रिया नाकपृष्ठम् अधिष्ठाय क्रीडतो द्रष्टुमिच्छसि प्रायोऽधुना ते सुरयूथनाथा आपारणीया इति देवी मे मति यत्तेऽनुकूलेश्वर विप्रगुप्ता न विक्रमस्तत्र सुखं ददाति अथाप्युपायो मम देवि छिन्द्या सन्तोषितस्य व्रतचर्यया ते ममार्चनं नार्हति गन्तुमन्यथा श्रद्धानुरूपं फलहेतुकत्वात् त्वयार्चितस्याहमपत्यगुप्तये पयोवृतेनानुगूढं तमीडिता स्वांसेन पुत्रमुपेत्य ते सुतान् गोप्तासि मारीचतपस्यष्टिधिष्ठिता उपधावपतिं भद्रे प्रजापतिमस्कल्मषं मां च भावयति पत्वा एवं रूपम् अवस्थितम्
नैतत्परस्माख्येयं पृष्ट्यापि कथञ्चन सर्वं सम्पद्यते देवी देवगुह्यं सुसंवृतं। श्रीशुकुवाच एतावदुक्त्वा भगवांस्तत्रैवान्तरधीयत अदितिर्दुर्लभं लब्ध्वा हरिर्जन्मात्मनि प्रभो उपाधावत् पतिं व्यक्ता पर्याकृत्य कृत्यवत् स वै समधियोगेन कश्यपस्तदबुध्यत प्रविष्टमात्मनि हरेरंसं ह्यवदित्येक्षणा सोऽदित्यां वीर्यमादत्य तपसां चिरसंवृतं समाहेतमनः राजन्दारुण्यग्नि यथानिला अदितेऽधिष्ठितं गर्भं भगवन्तं सनातनं हिरण्यगर्भो विज्ञाय समीडे गुह्यनामभि ब्रह्मोवाच जयोरुगाय भगवन्कुर्म नमोऽस्तु ते नमो ब्रह्मण्यदेवाय त्रिगुणाय नमो नमः नमस्ते प्रश्निगर्भाय वेदगर्भाय वेदसे त्रिनाभाय त्रिपृष्ठाय शिपिविष्टाय विष्णवे त्वामादिरन्तो भुवनस्य मध्यम् अनन्तशक्तिं पुरुषं यमाहुः कालो भवानी क्षिपति स विश्वं स्रोतं यथान्तः पतितं गभीरं त्वं वै प्रजानां स्थिरजङ्गमानां प्रजापति त्वं वै प्रजानां स्थिरजङ्गमानां प्रजापतीनामसि शम्भविष्णुः दिवौकसां दिवश्युतानां परायणं नोरिवमञ्जतोऽप्सु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामनप्रादुर्भावे सप्तदशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय।